मेघाहनाद घटा घटा घट घटा घाटा घटा दुर्घटा मंडूकस्य बको बको बक बको बाको बको दुर्बको विद्युत ज्योति चकीमकी चकमकी चाकीमकी दृश्यते इत्थम नंद किशोर गोपवनिता वाचस्पतिः पातुवः सजल जलद लीला विलासी वर्षर्तौ जीवन संपोषकश्चल संपदां संरक्षणाय कृतनिश्चयाः वार्तावली जीवन रसरूपिणो दर्शकाः स्वीकुर्वन्तु मम सत्यप्रियायाः स्नेहासिक्तम् अभिवादनम्। वर्षर्तुरस्ति जल संरक्षणाय उपयुक्ततमो वधिः प्रकृतिमातुः कृपा प्रसाद रूपमे तज्जलं यद्धि कृष्ण मेघैः समानीयते तन्न वृथा व्यपनेयम् अधिकाधिकं च तत् संकलयितुम् अस्माभिः सर्वैरेव कटिबद्धिर्भाव्यम् इति वदन् अहं सुनीलः जोशी विनम्रतया वन्दे मान्यानि दर्शकवृन्दानि। अहो भवदीयं वाङ्माधुर्यं सुनील नूनमेषः वाङ्माधुर्य गुणः एव लोकप्रियत्वादायकः भवति। तथ्यमस्ति भवत्याः वचने इदं चैव प्रतिपाद्यते वार्तावलीयेन अद्यतन सुभाषितेन वाङ्माधुर्यात् सर्वलोकप्रियत्वं वाक्पारुष्यात् सर्वलोकापकारी किं वा लोके कोकिलेनोपनीतम् को वा लोके रासभेनापराधः। वाणी की मधुरता के कारण मनुष्य सभी को प्रिय होता है, तो वाणी की कठोरता के कारण वह सभी का अहितकारी हो जाता है। इस संसार में कोयल ने किसी को क्या दिया और गंधर्व ने किसी का क्या अपराध किया, फिर भी वे वाणी के गुण दोष के कारण प्रिय अप्रिय जाने जाते हैं। It is because of the sweetness of speech that one is loved by all, and because of the harshness of it that one does harm to everybody. What has a cuckoo given to the world, or what crime has an ass committed in the world? लोकहितकारी लोकापकारी वा वाक् विभवम् आधाय वर्तमानो दृश्यते सकल लोकः। अस्मादेव च बहुविध लोक व्यवहारात् हिताहितकर्यः विविध घटनाः स्थानम् आवहन्ति वार्ता विश्वे। तासु च प्रमुखाः वार्ताः संकलय्य प्रतिसप्ताहं सज्जीक्रियन्ते अस्माभिः प्रवाही वार्ताः। तर्हि जानीमः काः सन्ति अद्य इमाः प्रवाही वार्ताः। भारतेन GSLV MK3 इत्येतत् प्रक्षेपयानद्वारा चन्द्रयान-द्वितीयस्य सफल प्रक्षेपणं विहितम्। प्रक्षेपणात् 48 दिने चन्द्रमसः दक्षिणीय ध्रुवे इदं यानम् अवतरिष्यति। चन्द्रमसः दक्षिणीय ध्रुवे यानस्य संयतावरोहकारी भारतं हि प्रथमं राष्ट्रं सेत्स्यति। राष्ट्रपति उपराष्ट्रपति प्रधानमन्त्रिभिः सह अशेष संसदा अभियानार्थम् अभिनन्दितम्। मुस्लिम महिलानां कृते न्यायप्रदानार्थं लोकसभया त्रिवारं तलाकोच्चार सम्बद्धं विधेयकम् अभ्युपगतम्। विधेयकेऽस्मिन् दण्डाधिकारिद्वारा प्रत्याभूतिः प्रावहिता अस्ति। विधिमन्त्रिणा प्रोक्तं यद् विषयोऽयं महिलाभ्यः न्यायसम्मानकरो वर्तते। करगिल विजयस्य 20 वर्षपूर्तिम् उपलक्ष्य विशिष्ट कार्यक्रमायोजनं राष्ट्रपतिना उपराष्ट्रपतिना प्रधानमन्त्री नरेन्द्र मोदिना च हुतात्मनां हौतात्म्यम् अभिवन्दितम्। रक्षामन्त्रिणा राजनाथ सिंहेन दिल्लीस्थे राष्ट्रिय युद्ध स्मारके वीर हुतात्मभ्यः श्रद्धाञ्जलिः समर्पितः। विदेशमन्त्रिणा एस जयशंकरेण संसदि निवेदितं यत् प्रधानमन्त्री नरेन्द्र मोदिना कश्मीर विषये मध्यस्थतायै न कदापि अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्पः सम्प्रार्थितः। भारतीय निश्चयं पुनः प्रतिपाद्य विदेशमन्त्रिणा प्रोक्तं यत् भारत पाकिस्तानयोर्मध्ये प्रलम्बिताः सर्वे विषयाः द्विपक्षीय रीत्या समाधातुं शक्यन्ते। बीएस येदियुरप्पाः कर्णाटकस्य नूतनो मुख्यमन्त्री। राज्यपालः वजुभाईवालाः तं पदगोपनीयतायै प्रतिश्रावितवान्। इतः पूर्वं कुमारस्वामी प्रशासनं विश्वासमतार्जने पराभूतम्। सर्वोच्च न्यायालयेन आम्रपाली समूहस्य 42,000 गृहक्रेतॄणां कृते सौकर्यम् आपादितम्। अस्य समूहस्य अपूर्ण गृहनिर्माण परियोजनानां प्रपूरणाय NBCC समवायो निर्दिष्टः। उत्तर प्रदेश मुख्यमन्त्रिणा योगिना आदित्यनाथेन सोनभद्र हत्याकाण्ड पीडित जनेभ्यः सर्वसम्भवं साहाय्यम् आश्वासितम्।
मृतकानां परिजनेभ्यः मुख्यमन्त्री साहाय्यकोषात् अन्य स्रोतोभ्यश्च 18 लक्षरूप्यकाणाम् अनुग्रहराशिं प्रदातुं दोषिणो विरुध्य कठोरव्यवहारार्थं च समाश्वासितम्। जपाने संसदः वरिष्ठसदनार्थं सम्पन्न मतदाने प्रधानमन्त्रिणः शिंजो आबेवर्यस्य शासिसंयुत्या बहुमतम् अवाप्तम्। अनया संयुत्या वरिष्ठसदनस्य 24,100 स्थानेषु 64 स्थानानि विजितानि। बोरिस जॉन्सनः ब्रिटेन देशस्य नूतन प्रधानमन्त्री संवृत्तः। प्रचण्ड बहुमतेन असौ कंजर्वेटिव पार्टीति दलस्य नेता चितः। रामटेक स्थितस्य कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य संस्कृत संवर्धन प्रतिष्ठानस्य च संयुक्त तत्त्वावधाने एकः संस्कृत पुस्तक विमोचन कार्यक्रमः नागपुरे सद्य एव सम्पन्नः। अस्मिन् कार्यक्रमे राष्ट्रिय स्वयंसेवक संघ प्रमुखस्य डॉक्टर मोहन भागवतस्य प्रमुखातिथ्ये संस्कृत कक्ष्या नामकं पुस्तकं लोकाय अर्पितम्। संस्कृत चलचित्र जगतः मोदमयी वार्ता। षडधिक संस्कृत चलचित्राणां प्रस्तुतेः पश्चात् सम्प्रति बॉम्बे टाकीस् इत्यभिहितेन चलचित्र समवायेन अहं ब्रह्मास्मि इति शीर्षक समन्वितं प्रथमं संस्कृत चलचित्रं निर्मितम्। इदं च ऑगस्ट मासस्य 9 दिनाङ्के अखिल विश्वे प्रदर्शयिष्यते। आज तू खाने में क्या लाई है? पहले तू दिखा। अरे आज शाम को चलते हैं। हाँ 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 पक्का। ये देख मैं तेरे लिए भिंडी लेके आई। पालक लाई हूँ। अरे दीदी, ये क्या आदत पाल रखी है? रोज की गर्भ निरोधक गोली? हाँ तो नहीं, मैंने सुना है कि रोज ब्रश करने से दांत घिस जाते हैं। कि रोज नहाने से इंसान गल जाते हैं। और रोज रोज रोटी खाने से तू भी रोटी जैसी गोल बन जाएगी। वहम पालने से अच्छा है अच्छी आदत पालना। नए जमाने की गर्भ निरोधक गोलियां हैं आसान, असरदार और भरोसेमंद और खाई जा सकती है हर रोज। तभी तो विश्व भर में करोड़ों महिलाओं को है गोली में विश्वास। सुनील, साम्प्रतिकी वर्षर्तुस्नाता हरितिमावेष्टिता नवकिसलया भूषिता च प्रकृतिललना सुतरां सम्मोहयति माम्। इयमेव च प्रकृतिशोभा संवर्धिनी वर्षर्तुः उद्बोधयति यस्मान् जलमहत्त्वं परिज्ञातुं जगतो जीवनाय अतिमहत्त्वशालिनीं जलसम्पदं सम्यक्तया संरक्षितुं चापि। आम्, जलदानमपि दानविधासु अनन्य साधारणम्। पुरा काले तु स्थाने स्थाने लोकसौकर्यार्थं जलकूपाः जलसञ्चयिन्यः च अवर्तन्त, परम् अधुना तु अनेकत्र जलाभावो दरीदृश्यते। दैनन्दिन व्यवहारार्थमपि जलक्रयणाय विवशीभूताः इव लक्ष्यन्ते जनाः। एनामेव च दारुणस्थितिं साधयितुं सर्वैरेव अस्माभिः प्रयतनीयम् एकमेकमपि जलबिन्दुं सङ्ग्रहीतुम् उत वा जलसञ्चयनार्थम्। जलसंरक्षण सम्बन्धिनीम् आस्माकीनां पुरातनीं परम्परामेव अत्र पुनः प्रतिपादयति वार्तावलीयं वृत्तमेतत्। जीवातु भूतं परमं जलं विना तत् कुतो जीवनम्। अन्नरसादिषु समुद्भवस्तु पृथिव्यामेव तस्यां पृथिव्यां यत्र वनस्पतिरवाप्यते विविधायतेऽपि ओषधयः वनस्पतयश्च तावद् विना जलं कथं कुतश्च स्युः विद्यमानाः। जलतत्त्वमेव सृष्टेः आरम्भिकं तत्त्वम्। वस्तुतः सृष्ट्यां पृथिवी विशिष्टा तत्र च जलतत्त्वम्। परं कथमिव पृथिव्यां जलं विपरिणमते साक्षात् जीवनस्वरूपम्। पुरातनी संस्कृत संयुता स्मदीया शास्त्र सरणिः किं किं क्व कथं च निरूपयति जलतत्त्वमाहात्म्यं तत्रापि आधुनिक विज्ञानापेक्षी वर्तते वा न वा तत्तत् वचनम् इति सन्दिहानाः भवेयुरेव अस्मासु नैके जनाः। आपोहिष्ठा मयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः
तस्मा अरंगमामवः यस्य क्षयाय जिन्वथ इत्येवं मंत्रेषु सर्वदा जलस्य सुखकरत्वं सुखमयत्वं अथ च बलवर्धकत्वं च सर्वदा तैः प्रशंसितं वर्तते। वेद में जल के लिए आपः शब्द का प्रयोग हुआ है। आपः विश्वस्य भेषजी, जल को सभी प्रकार की उत्पत्ति का मूल कारण माना गया है। विज्ञान भी इसको इस रूप में स्वीकार करता है। जल माहात्म्यस्य वेदोपनिषद वचन पर विशद वर्णनम तो वस्तुतो बहुविध तथ्यानां दिग्मात्रम्। तद्यथा जलभाव प्रभावं निरीक्ष्य जलाभाव रूपां विपन्नतां च वीक्ष्य देशनाम्नाम् आप्तिस्तु जीवनाय जलं कियत् महत्वाधायकम् इत्येतत् तथ्यं निरूपयति। देशो नद्यम्बु वृष्ट्यम्बु सम्पन्न व्रीहिपालितः स्यान् नदीमातृको देवमातृकश्च यथाक्रमम्। एवं सत्यपि जलतत्त्वमाहात्म्यात् सुपरिचितैः अस्मदीयैः शास्त्रकारैः तादृशानामपि वैदेशिक भूभागानां नामान्यपि सिकता सैकत सिकतादिवत् आख्याभिः उद्घुष्टान्येव। विपुले वाङ्मये सांस्कृते साहित्यिकं किं वा आलङ्कारिकं वचो वैविध्यं जलोत्पत्ति तत्प्रयोग संरक्षणादि विषयम् अवलम्ब्य संस्कृतज्ञानस्य प्रासंगिकतां सुविशदयत्येव। धूमज्योतिः सलिलमरुतां सन्निपातः मेघः मेघे एवं भूतानि तत्त्वानि भवन्ति ततः तत्सलिलं प्रवर्तयति तच्च सलिलं पृथिव्यामागतं सलिलं सर्वथा जीवनाय उपकारकं भवति। सर्वे जीवास्तेनैव जीवन्ति। औषधिष्वपि जलमेव प्रवर्तते चन्द्रमसि जलमेव भवति। साक्षात् आलङ्कारिकमेव कविकृत प्रसंगोपस्थापनम् इति निरूप्य पुरा प्रभृति जलसञ्चेतनारूपो विषयः प्रश्नकण्टकैस्तावत् न प्रयोज्यः। यतः सदा प्रासंगिकतां भजमानं जलसम्बद्धं वैज्ञानिकं विवेचनमपि संस्कृते समवाप्तम्। रई और प्राण से सृष्टि का आरंभ होता है और अंत में वहाँ रई का अर्थ करते हुए जल आता है। जल और उष्णता को मिलाकर ही सृष्टि शुरू होती है, ऐसा वैज्ञानिक निष्कर्ष भी है। क्योंकि जल का जब उष्णता के साथ एक निश्चित अनुपात में संबंध होता है तो उससे जीवन की क्रिया शुरू होती है। पृथ्वी के ऊपर जो भी जीव जंतु हैं, जितनी प्रकार के की यहाँ सृष्टि हुई है, वस्तुतः वह पृथ्वी के अंदर में रहने वाले जल के द्वारा जो एक प्रक्रिया होती है उसी की अभिव्यक्ति के रूप में हम सभी और सभी जीव जंतु यहाँ उपस्थित हैं। वस्तुतः केवलं न जीवनार्थमेव अपितु जीवन संरक्षणार्थमपि जलतत्त्व संयुतं विवेचनं शक्यते पुरस्कर्तुं। यथा हि पुरा राजभिः तदीयैरद्वितीय शिल्पकारैश्च दुर्ग विनिर्माण प्रसंगे जलतत्त्व महत्त्वम् अङ्गीकृत्यैव उन्नतोन्नतम् अभेद्यं दुर्गमात्रमपि विशेषतो विरच्यते स्म। यदा च रक्षाक्षेत्र संबद्धस्य दुर्गस्य नाम यत्यागतं तर्हि कथं नहि तटवर्ती प्रदेशानां पत्तनानां वाणिज्यार्थमपि परोक्षापरोक्षतया पुराकालिकः गौरवेणान्वितः भारतीय इतिहासः जलतत्त्वसु सम्पन्नतावशात् विशिष्यते इत्यपि क्वास्ति अप्रच्छन्नम्। वार्तावली वृत्तं डीडी न्यूज़। प्रकृतिप्रियाः सुहृदो दर्शकाः मेघाच्छन्नं नभः विलोभनीयमेव किमपि दृश्यं साकारयति। ततश्च शनैः शनैः आविर्भूयमाना चंद्रलेखा कविमनांसि सुतराम् आमोदयति। कवि हृदय सुनील सत्यमिदं तथापि कदाचन बालवर्गार्थम् आत्मीय भूतोऽयं चन्द्रमातुलः आधुनिक वैज्ञानिकानाम् अन्तरिक्षशास्त्रज्ञानां च कृते ज्ञानार्जनस्य अभिनव स्रोतोरूपः परिलक्ष्यते। तस्मादेव च मन्ये अशेषोऽपि वैज्ञानिकानुसन्धातृवर्गः चन्द्रमसस्तले अवरोहणाय चन्द्रमसश्च धरातल पर्यावरणादि परिज्ञानाय च समुत्कण्ठितः सन्दृश्यते।
अस्मिन् च गहनानुसन्धातृवर्गे अग्रक्रमे वर्तते भारतराष्ट्रम्। अनतिचिरमेव च तेन चन्द्रानुसन्धानकरं महत्वाधायि चन्द्रयान-द्वितीयं चन्द्रमसः दक्षिणीयध्रुवं प्रति प्रक्षेपितमस्ति। भारत गौरवेण आनन्दन्तो दर्शकाः विश्वस्मिन्नपि विश्वे भारतस्य प्रतिष्ठावर्धकम् एतत् चन्द्रयान द्वितीयाभियानं सविस्तरं विशदीकर्तुं प्रस्तूयते अत्र विशेषवृत्तमेकम्। 5, 4, 3, 2, 1, 0 क्षणमेतदासीत् यद्धि प्रत्येकमपि भारतवासिना सोत्कण्ठं प्रतीक्ष्यते स्म। प्रक्षेपणात् पूर्वमेव 30 कोट्यधिकैकार्बुदमिताः देशवासिनः इसरो इति भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य वैज्ञानिकाश्च प्रतीक्षमाणाः आसन् 43 कलोत्तरद्विवादनवेलाम्। नियतसमये स्वकीयावयवेषु त्रिवार्णिकराष्ट्रियध्वजं सन्धार्य यदा देशस्य सामर्थ्यातिशायि GSLV Mk3 Mark 1 इति प्रक्षेपयानं चन्द्रयान-द्वितीयम् आधाय अन्तरिक्षं प्रति प्रोदडीयत तदा गौरवोन्नतः आसीत् प्रत्येकं देशवासी। ततोऽनन्तरं नभो विद्यत् प्रक्षेपणयानमिदं चन्द्रमसं प्रति प्रातिष्ठत। आशानुरूपं प्रक्षेपणसम्बद्धानि अशेषपरिणामानि त्रुटिशून्यानि आसन्। I am extremely happy to announce that GSLV Mark III vehicle successfully injected Chandrayaan-2 in the defined orbit. श्रीहरिकोटा स्थितात् सतीश धवन केन्द्रात् एतत् प्रक्षेपणस्य प्रायशः 16 कलानन्तरं GSLV Mk3 Mark 1 इत्यमुना प्रक्षेपणयानेन पृथिव्याः नियतकक्षायां चन्द्रयाने प्रतिष्ठापिते सति अस्याभियानस्य प्राथमिकचरणः पूर्णतां गतः। इतः परं चन्द्रयानं चन्द्रमसं प्रति अग्रेसरिष्यति। आगामिनि 48 दिवसावधौ 3.5 किलोमीटर मिताधिकम् अन्तरालम् अतिक्रम्य सितम्बर मासिके 7मे दिने यानमिदं स्वकीयं गन्तव्यं सम्प्राप्स्यति। 8.3 किलोग्राम भारयुतं चन्द्रयान-द्वितीयं चन्द्रमसः दक्षिणध्रुवे अवरोक्ष्यति, यत्र न कश्चनापि अन्यदेशः अधुनावधि सम्प्राप्तः। स्वदेशीयतन्त्रज्ञानेन निर्मितं चन्द्रयान-द्वितीयं सन्धत्ते भागत्रयं। लैंडर अर्थात् अवरोहकम्, ऑर्बिटर अर्थात् कक्षापरिभ्रामकं, रोवर अर्थात् पर्यटनकारी च। ऑर्बिटर लैंडर चेति उभयभागौ पृथिव्या सह साक्षात् सम्पर्कयुतौ भविष्यतः, परञ्च रोवर इति तृतीयः भागः साक्षात् संवादाय अक्षमः। रोवर इति नामधेयो भागः सौरोर्जसा प्रचलिष्यति। स्वकीय षट्चक्राणां साहाय्येन च चन्द्रमसि अटन् मृदायाः पाषाणखण्डानां च प्रतिरूपाणि सङ्कलयिष्यति। ऑर्बिटर इति भागः चन्द्रमसः कक्षायाः परिक्रमां समारप्स्यति। अवरोहणानन्तरं च लैंडर इति अवरोहकभागात् रोवर उत वा पर्यटको भागश्च बहिः निर्गमिष्यति। वैज्ञानिकपरीक्षणार्थं च चन्द्रतले अटिष्यति। चन्द्रयान-द्वितीयस्य उद्देश्यं चन्द्रमसो विषये अस्माकं ज्ञानवर्धनं, मानवहितकारी अन्वेषणं च अस्ति। चन्द्रमसः अस्पृष्टभागे भारतस्य वैज्ञानिकसामर्थ्यप्रख्यापनाय प्रक्षेपितमिदं चन्द्रयान-द्वितीयं नास्ति केवलम् उड्डयनमात्रम्, अपि तु अन्तरिक्षशक्तिरूपेण भारतस्य प्रतिष्ठापनारूपः कल्पते महानेशः पदक्षेपः। वार्तावल्यै गवीषद्विवेदी, DD न्यूज़। पहला अक्षर अ रट लो तो व से एक विद्वान होगा।
पक्की होगी बुनियादें तो हंसे हिंदुस्तान होगा। पहले करो शुरुआत करो, करो तो पक्की बात करो। वंडर सीमेंट, एक परफेक्ट शुरुआत। आपका लेटर। सबरे नमस्ते, हम हैं बस जो आपके बच्चे को कर देते हैं बस। याद होगा आपको, अभी तो आपकी मुन्नी के साथ हंस खेल के गए थे। हम फिर से आ रहे हैं उससे मिलने। जल्द मिलते हैं। दस्त ऐसे दस्तक देकर नहीं आते, दस्त के लिए तैयार रहना। घर में ORS और जिंक है ना? दस्त की इलाज में देरी हुई तो शरीर में पानी और पोषण की कमी जानलेवा हो सकती है। इसलिए दस्त शुरू होते ही ORS और जिंक शुरू करें। दस्त के लिए तैयार रहना। घर में ORS और जिंक है ना? अस्य चन्द्रयानाभियानस्य वृत्तमालक्ष्य दर्शकाः वयं सर्वेपि भारतीयाः गौरवातिशयम् अनुभवामः। प्रणतयश्च सन्ति मदीयाः अस्मदीयवैज्ञानिकानाम् अनुसन्धाननिरतानां च विद्वद्वरेण्यानां मेधा प्रतिभा प्रगल्भतायै। किं किं न साधयति कल्पलतेव विद्या इत्येषा सूक्तिः सार्थतां नीतास्ति एभिः इति मे दृढं मतम्। एतदर्थं चैव प्रियप्रेक्षकाः शनैः शनैः सर्वेभ्यः संस्कृतशिक्षणाय कृतनिश्चयास्ति वार्तावली। संस्कृतशिक्षणमेव नूनं कमपि जनम् उपनेष्यति अस्मदीय पुरातनवाङ्मये निहित ज्ञानोदधिं प्रति। तर्हि तदर्थं प्राथमिकप्रयासत्वेन अग्रेसरणीयमस्ति सम्प्रति संस्कृतशिक्षणकक्षां प्रति। नमस्कारः। अव्ययपदं वर्तते यावत्, अपरं च वर्तते तावत्। तो यावत् तावत् इत्यनेयो अभ्यासं करिष्यामः। यावत् पर्यन्तं मम दृष्टि गच्छति तावत् पर्यन्तं छात्राः सन्ति। यावत् पर्यन्तं मम दृष्टि गच्छति तावत् पर्यन्तं प्रकाशः अस्ति। यावत् पर्यन्तं उपरि मम दृष्टि गच्छति तावत् पर्यन्तम् आकाशः अस्ति। यत्र सत्सङ्गः भवति यावत् पर्यन्तं मम दृष्टि गच्छति तावत् पर्यन्तं सज्जनाः सन्ति। तो एवं यावत् पर्यन्तं तावत् पर्यन्तं। कूपीद्वयं यावत् जलम् अस्यां कूप्याम् अस्ति तावत् जलम् अस्यां कूप्याम् अस्ति। यावत् जलम् अस्यां कूप्याम् अस्ति तावत् जलम् अस्यां नास्ति। यावत् जलम् अस्मिन् चषके वर्तते तावत् जलम् अस्मिन् नास्ति। तर्हि यावत् तावत्, यावत् अहं हसामि तावत् सर्वे हसन्ति। अधुना अहम् एकं श्लोकं वदामि। यावत् स्मरणे वर्तते तावत् वदामि। एकां कथां वदामि। यावत् स्मृतो वर्तते तावत् वदामि। यावत् शक्ति वर्तते तावत् चलामि। यावत् जानामि तावत् वदामि। यावत् पर्यन्तं यमुना अस्ति तावत् पर्यन्तं स्वच्छता करणीया। यावत् पर्यन्तं जलम् अस्ति तावत् पर्यन्तं जीवाः वसन्ति। यावत् चरणयोः शक्ति अस्ति तावत् सञ्चरणीयं। यावत् जीवनं वर्तते तावत् सत्यं वदनीयं। साम्प्रतम् एकं गीतं। यावत् देहे शक्तिरस्ति तावत् कार्यं करणीयं। यावत् लोचन दृष्टिरस्ति तावत् शास्त्रं पठनीयं। यावत् दन्ताः सुस्थाः सन्ति तावत् उच्चैः हसनीयं। यावत् कंठे ऊर्जा अस्ति तावत् सूक्तं वदनीयं। यावत् आवश्यकता अस्ति तावत् धनं व्ययनीयं। यावत् पानीयम् अनिवार्यं तावदेव प्रयोजनीयं। यावत् संसारे स्थितिरस्ति तावत् सत्यम् आचरणीयं। यावत् देहे शक्तिरस्ति तावत् कार्यं करणीयं। अस्तु, सम्पन्नायं कक्षा। आगामी कक्षायां पुनः समागमिष्यामः। तावत् पर्यन्तं नमस्कारः। अयि सहयोगिनी शिक्षण क्रमानन्तरं सम्प्रति किमस्ति पुरस्तात्
संस्कृतासेविनः प्रियदर्शकाः वार्तावल्यां परिधिप्रभागान्तर्गतं प्रामुख्यं भजते आस्माकीना गीतानुवादस्पर्धा। साम्प्रतं च वयं प्रयतामहे अस्यां भारतस्य विविधप्रादेशिकगीतानां संस्कृतानुवादाय। अस्मिन्नेव चक्रमे आस्माकीनं सद्यस्तनं स्पर्धागीतमस्ति कन्नडा भाषिकम्। ಚಲನೆ ಮರೆತು ನಿಂತಿರಲು ನಾದಮಯ ಹೇ ಲೋಕವೆಲ್ಲ ನಾದಮಯ। जीवन चैत्र नाम्नः चलचित्रात् आदत्तमिदं रसमधुर गीतम् अनुद्य भवद्भिः दर्शकैः यथाशीघ्रमेव अस्मभ्यं प्रेषणीयम्। कन्नडा भाषाम् अजानन्तोऽपि दर्शकाः अन्तर्जालपटेषु अस्य गीतस्य आङ्ग्ल-हिन्दी भाषिकानुवादान् अधिगम्य प्रयतितुं शक्नुवन्ति संस्कृतानुवादाय। महाव्यापकः अन्तर्जालस्तु महाश्रोतो रूपोऽस्ति, तर्हि सत्वरं कृतप्रयासाः भवन्तु। अत्र च पट्टिकायां निर्दिष्टतिथिपर्यन्तं प्रेषयन्तु स्वकीयान् वार्तावली नियमानुसारिणः अनुवादान्। निर्णयदिवसोऽपि अत्रैव द्रष्टव्यः। दर्शकाः महाव्यापिनी अन्तर्जाले एव वर्तते वार्तावलीयं ट्विटर फेसबुक सञ्जालद्वयम्। तत्र च नित्यशः वयम् अधिगच्छामः भवतां प्रचुरसङ्ख्याकाः रञ्जक प्रोत्साहक प्रतिक्रियाः। भवत्स्नेहसुधाभिः अनुगृहीताः वयं वार्तावलीं नित्यशः विलोक्य सततं प्रतिस्पन्दन प्रेषणैः अस्मान् प्रोत्साहयितुं साधुवादाः सर्वेभ्यः। सर्वदा सर्वथा च अनुगृहीताः स्मः वयम्। सुनील पश्यतु घटीयन्त्रं सूचयति इदं कार्यक्रमस्य उपसंहारवेलाम्। अपि नाम समाप्तः अर्धहोरावधिः। तर्हि सुजन दर्शकाः इदानीम् अनुज्ञेयाः वयम् आगामिनि सप्ताहे नूनमेव पुनरागमिष्यामः। जल संरक्षण जल संवर्धनं च मा विस्मरन्तु भवन्तः। पर्जन्यकालोऽयं प्रभूत जल सम्पद्दायको भवतु भवतां कृते। शुभं भवतु। नमो नमः। कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती, कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती। जीवनं प्रवाहाय स्वनवम् अग्रनय बन्धो हि कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती। जले महाघोरे कुंभीरनिवासा, कुंभीराणां नाशः ध्रुवं कालपरिहासः। नदी जले महाघोरे कुंभीरनिवासा, कुंभीराणां नाशः ध्रुवं कालपरिहासः। वाहो तव वलं ध्रुवं करिष्यत शमं घोरं मा भै बन्धुहे। कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती। जीवनं प्रवाहाय स्वनवम् अग्रनय बन्धो हि कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती। कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती। कुंकुम कुंकुम मेघाकर जंती, कुंकुम कुंकुम जय जपी आयाती।